दक्षिणकालिका ध्यानम् करालवदनां घोरां मुक्तकेशिं चतुर्भुजां कालिकां दक्षिणां दिव्यां वंडवाला विभूषितां सत्यश्छिन्नशिरः खड्ग वामाधोर्धकराम्बुजाम् अभयं वरदं चैव दक्षिणाधोर्धपाणिकं महामेघप्रभं श्यामं तथा चैव दिगम्बरीं कण्ठावसक्तमण्डाली गलद्रुधिरचर्चितां कर्णावतं शतनीता शवयुग्मभयानकं घोरदंष्ट्रं कलालस्यां पीनोन्नतपयोधरं शवानङ्करसङ्घातै कृतकाञ्चिं हसनमुखीं श्रिक्कद्वयगलद्रक्तधारा विस्फुरिताननां घोररावङ्महारौद्रीं श्मशानालयवासिनीं वालार्कमण्डलाकार लोचनतृतीयान्वितां दन्तुरां दक्षिणव्यापी मुक्तालम्बिकचोच्चयं शवरूपमहादेव हृदयोपरि संस्थितं शिवाभिर्घोररावाभिः चतुर्दिक्षु समन्वितं महाकालेन च समं